चतुस्त्रिंशम् सम्भाषणम् विवाहात् परम् विवाहः समाप्तः अस्ति इतः परम् आनीतानि वस्तूनि ददातु जगदीश अम्ब अहम् ओङ्कारनिलयतः कटान् आनीतवान् हरिनिवासतः महाजलपात्रम् आनीतवान् मधुकृपातः चषकान् आनीतवान् एतत् सर्वमपि अद्य यानेन नेष्यामि पञ्चदश ध्वनिमुद्रिकाः कुतः केशवनिलयतः ध्वनिमुद्रिकाः आनीतवान् विस्मृतवान् आसम् ताः अपि अद्य नेष्यामि प्रतिनिवेशिनी गृहतः अहम् स्थालिकाः आनीतवती खलु

అనుజం శిశిరగృం ప్రవాన్ సవధానం గచ్చతు